ह्रीं नमः पदसी श्यामं वर्णाख्यं चितवासनं पदम्बो नायकं ध्यायेतन्नाथुर्वती तमेव ब्रह्मा विष्णु तमेव परमेश्वर त्वमेव परमात्मा त्वं सर्वात्मने नमः। ॐ वटुधावणे ओम अयमारंभ शिवाय शुभं भवतु सर्वमंगल्यं परमं शुभं नारायणं नमस्कृतं सर्वकर्माणि कारये कलियुगकालसिद्ध्यर्थं पूजितोषसुरासुरे सर्वविघ्नविनाशाय गणाधिपतये नमः। स्वस्ति श्रीगणेशाय नमः। ओम सुमुखाय कदन्तस्य कपिलवज्रकर्णकलं धोतरश्च विकटो विघ्ननाशनाय धूम्रकेतुगणाध्यक्ष भालचन्द्रगजाननद्वादशैतानि नामानि जपठे शृणुयादपि विद्यारम्भे विलाये च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नतस्य विलायते वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभं निर्विघ्नं कुरुदेव सर्वकार्येषु सर्वदा। श्रीमान् महद्गणाधीशभ्यो नमः। सर्वेभ्यो ब्रह्मणेभ्यो नमः। ओम मूलते मूलस्य दिव्यते सद्धायं सत्ता भवनस्य धात्रे मुदेविंद्र संपुदेविंद्र मुदेविंद्र माहिंद्यो धन्यमते धेनुहि देवान् धेनुहि यज्ञपति धेनुहि मंत्रगन्धादि ग्रहफलं महत्त्वादि संतनोरादिवतत्पुंसां दुर्भापयसुति महानुसारे नमो पन्नाय च पन्नासवाय च नमो कुलाणाय नमो आकीर्तिर्धोवाय नमः। ओम श्रीयतेवत्सवत्न्यवरदेवासुनक्षत्राय सूर्यातं ईशनेशानं महेशानं सर्वलोकमहेशानं च परिजापापुष्पाय च पुष्पे गणपति प्रसन्नामन्त्रनारी कलस्वसनं ओम वरुणस्य तन्मनमसि वरुणस्य ऋतसदन्यसि वरुणस्य ऋतसदनमासीदं वरुणाय नमः। वरुणाय मावाहिनीं ओम तातारमिन्दं पितारमिन्दं वेहवे सुभवासुरमिन्दं हयामे शुक्लं पुरुषमिन्दं स्वस्ति नो भगवान् इंद्रादि दशदिवपालेभ्यो नमः। इंद्रादि दशदिक्पालेभ्यो मावहमे इंद्रादि दशदिक्पालेभ्यो त्रागच्छतः तानेश्वरी नमस्तुभ्यं रूपशोकप्रदायिनी स्थानकामपदेवी सदा मंगलकारिणी ग्रामदेवताय नमः। ग्रामदेवता मामहे ग्रामदेवता प्रागच्छतः। ओम सर्वमंगल्यमंगल्यं शिवसर्वार्थसाधिके शरण्ये गौरी नारायणी नमस्तुते। इष्टदेवता नमः। इष्टदेवता मामहे इष्टदेवताय प्रागच्छतः। यः गच्छयति सप्रादिष्टानं गुरु मम पूजाविधानम्। ओम वरुणाखण्डपूजितं सर्वदेवताभ्यो नमः। देवो विधानं पुरुषोत्तमं नाथनाथ सर्वज्ञो सर्वेश्वरो फलप्रभवः। वरुणाखण्डपूजितं सर्वदेवताभ्यो शुद्ध पञ्चामृतं स्नापयामि। कुरुस्नानं महाप्रभो पञ्चामृतस्नान्ते पुनः शुद्ध जलेन स्नापयामि। तपमेह पदयन्ति जिह्वागतस्य धारां सोमवारी काष्ठानिर्मिभिः पिन्नवाः। वरुणाखण्डपूजितं देवताभ्यो सिन्दूरं समर्पयामि। चन्दनस्य महत्पुण्यं पवित्रं पापनाशनम्। वरुणाखण्डपूजितं सर्वदेवताभ्यो पुष्पं समर्पयामि। ओम पदरी कंडकेश्वरी सर्वपापक्षयं धूपदीपं समर्पयामि। धूपदीपं आगमयं स्वधा नमः। ओम नैवेद्यं संस्कार वीक्षणं प्रोक्षणं दैवं तारं चापमुद्रं धनुमुद्रां महामुद्रां शंखमुद्रां श्री अमृत नैवेद्यं स्वाहा। ओम